श्री बुधअ ओम बोध नमः ओम बोधाचिताय नमः ओम सौम्याय नमः ओम सौम्य नमः ॐ शुभप्रदाय नमः ॐ दृढव्रताय नमः ॐ दृढफलाय नमः ॐ स्तुतिजालप्रबोधकाय नमः ॐ सत्यवासाय नमः ॐ सत्यवचसे नमः ॐ श्रियसाम्पतये नमः ॐ अव्यय्याय नमः ॐ सोमजाय नमः ॐ सुखदाय नमः श्रीमते नमः ॐ सोमवंशप्रदीपकाय नमः ॐ वेदविदे नमः ॐ वेद नमः ॐ वेदान्तज्ञानभास्कराय नमः ओम विद्या विचक्षणाय नमः ओम विदुषे नमः ओम विद्वत् प्रीति कराय नमः ओम रूजवे नमः ओम विश्वानुकूल संचाराय नमः विशेषविनयान्विताय नमः ॐ विविदागमसारज्ञाय नमः ॐ वीर्यवते नमः ॐ विगतज्वराय नमः ॐ त्रिवर्गफलदाय नमः न्ताय नमः ॐ त्रिदशाधिपपूजिताय नमः ॐ बुद्धिमते नमः ॐ बहुशास्त्रज्ञाय नमः ॐ बलिने नमः बन्धविमोचकाय नमः ॐ वक्रातिवक्रगमनाय नमः ॐ वासवाय नमः ॐ वसुथाधिपाय नमः ॐ प्रसन्नवदनाय नमः य नमः ॐ नमः ॐ वाग्विलक्षणाय नमः ॐ सत्यवते नमः ॐ ससत्यसङ्कल्पाय नमः ॐ सत्यबन्धवे नमः ॐ सदादराय नमः ॐ सर्वरोगप्रशमनाय नमः ॐ सर्वमृत्युनिवारकाय नमः वाणिज्यनिपुणाय नमः ॐ वाश्याय नमः ॐ वाताङ्गाय नमः ॐ नमः ॐ स्थूलाय नमः स्थैर्य गुणाध्यक्षाय नमः ओम स्थूल सूक्ष्मादि कारणाय नमः ओम अप्रकाशाय नमः ओम प्रकाशात्मने नमः ओम घनाय नमः गणभूषणाय नमः ॐ विधिस्तुत्याय नमः ॐ विशालाक्षाय नमः ॐ विद्वज्जनमनोहराय मनोहराय नमः चारुशीलाय नमः ॐ स्वप्रकाशाय नमः ॐ चपलाय नमः ॐ जितेन्द्रियाय नमः ॐ उद्मुखाय नमः खा सकता ये नमः ओम गदाधीपतये नमः ओम हरये नमः ओम सोमेवचर संजाता ये नमः ओम सोमप्रियकरा ये नमः महते नमः ॐ सिंहाधिरूढाय नमः ॐ सर्वज्ञाय नमः ॐ शिखिवर्णाय नमः ॐ शिङ्कराय नमः पीताम्बराय नमः ॐ पीतवपुषे नमः ॐ पीतचत्रध्वजाङ्किताय नमः ॐ खड्गचर्मधराय नमः ॐ कार्यकर्त्रे नमः कलुषहारकाय नमः ॐ आत्रेयगोत्रजाय नमः ॐ अत्यन्तविनयाय नमः ॐ विश्वपवनाय नमः चाम्पेयपुष्पसङ्काशाय नमः ॐ चारणाय नमः ॐ चारुभूषणाय नमः ॐ वितरागाय नमः ॐ वीतभयाय नमः ॐ विशुद्धकनकप्रभाय नमः ॐ बन्धुप्रियाय नमः ॐ बन्धमुक्ताय नमः ॐ बाणमण्डिलसंस्कृताय नमः ॐ अर्केशाननिवासस्थाय नमः ॐ तर्कशास्त्रविशारदाय नमः ॐ प्रशान्ताय नमः ॐ प्रीतिसंयुक्ताय नमः ॐ प्रियकृते नमः प्रियभूषणाय नमः ॐ मेधाविने नमः ॐ माधवसक्ताय नमः ॐ मिथुनाधिपतये नमःधिये नमः कन्या राशिप्रियाय नमः ॐ कामप्रदाय नमः ॐ घनफलाश्रयाय नमः इति श्रीबोध अष्टोत्तरशतनामावली सम्पूर्णम्